व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृष्टैरिंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटलस्य विषये सम्बद्धाः समेऽपि विद्वांसः समे जिज्ञासवः छात्राः सर्वेऽपि सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकाः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने तत्र एतस्य सूत्रस्य विषये तत्र विचारः सञ्जातः यत् एतत् सूत्रं किमर्थम् उच्यते तद्विषये समाधानं सञ्जातम्। अद्य किञ्चित् अन्यत् चिन्त्यते तस्मिन्नेव प्रसमये प्रकरणविषये। तत्र अनुपत्तिपरिहारविषये अत्र वार्तिकम् अस्ति। सतो निमित्ताभावात् पदसंज्ञाभावः। एतस्य तात्पर्यं भाष्यकारः स्थापयति। सन् प्रत्ययो येषां कार्याणां न निमित्तं राज्ञः पुरुषः इति सः लुप्तोऽपि अनिमित्तं स्यात् राजपुरुष इति। तात्पर्यं किमस्ति एतस्य? विद्यमानः प्रत्ययः येषां कार्याणां निमित्तं न भवति। यथा राज्ञः पुरुषः इत्यत्र विद्यमानः अत्र ङस् प्रत्ययः तत्र स्वादिषु सर्वनामस्थाने इति सूत्रेण विहितस्य पदसंज्ञायाः तत्र निमित्तं न भवति। तो यदा अत्र समासः भवति राजपुरुषः इत्यत्र तदापि प्रत्ययलोप प्रत्ययलक्षणम् इति सूत्रेण अत्र ङस् प्रत्यय बुद्धिं विधाय अत्र यजिमम् इति सूत्रेण भव संज्ञायाः बाधात् अत्रापि स्वादिष्ट सर्वनामस्थाने पदसंज्ञा न भवति। यदा पदसंज्ञा न स्यात् पदसंज्ञाभावात् अत्र राजन् इति नकारस्य लोपः कथं स्यात् इति तत्र दोषः। अपि च तत्र प्रत्यये विद्यमाने यथा अल्लोपो न इति सूत्रेण तत्र अनः नकारस्य लोपः भवति तथैव अत्रापि स्यात्। तेन राजपुरुषः इति न स्यात् राज्यपुरुषः इति स्यात्, राज्ञपुरुषः इति स्यात्। एवं रूपेण केचन दोषाः तत्र भवितुमर्हन्ति। तस्मिन् विषये एतस्य समाधानं भाष्यकारः कथयति। अस्तु तस्याः अनिमित्तम्, अर्थात् तत्र भवसंज्ञाया बाधात् पदसंज्ञायाः निमित्तं न भवति ङस् प्रत्ययः। तेन किमायाति या स्वादौ पदम् इति पदसंज्ञा तस्य अनिमित्तं भवति। अर्थात् स्वादिष्ट-सर्वनामस्थाने विहितायाः पदसंज्ञायाः अयं विषयः न भवति। किन्तु या तु सुबन्तम् इति पदसंज्ञा सा भविष्यति। अर्थात् तं ङस् प्रत्ययं मत्वा यद्यपि स्वादिष्ट सर्वस्थाने इति सूत्रेण अत्र पदसंज्ञा न भवति
तस्य अनिमित्तं भवति, किन्तु सुप्तिगन्तं पदम् इति सूत्रेण तु पदसंज्ञा भवितुमर्हति। यदा सुप्तिगन्तं पदम् इति सूत्रेण पदसंज्ञा भवति तर्हि नकारस्य लोपः स्यात्, राजपुरुष इति रूपं स्यात्, न कश्चन दोषः। तत्रापि एकः आक्षेपः भवति, सत्येतत् प्रत्यये आसीत् अनया भविष्यति, अनया न भविष्यति। अर्थात प्रत्यये सति यत् आसीत् यत् अनया भविष्यति, अनया न भविष्यति। अर्थात अनया संज्ञया एतत् कार्यं न भविष्यति, अनया संज्ञा भविष्यति। एवं रूपेण विचारः यः भवत्, तत्र लुप्ते इदानीं प्रत्यये यावत् एव अयावतः एव अवधेः स्वादौ पदम् उपसंज्ञा तावत एव सुबन्त इति पदम्। अर्थात प्रत्यय लुप्ते यथा प्रत्यय लोपे प्रत्ययलक्षण सूत्रेण तत्र प्रत्ययम् आदाय तत्र स्वादिशब्दसारी पदसंज्ञा भवति, तथैव प्रत्ययलोप प्रत्ययलक्षण सूत्रेण प्रत्ययम् आदाय सुप्तिगन्तम् इति पदम् इति सूत्रेण पदसंज्ञा भवति। तर्हि अत्र प्रत्यक्षेण यजादिपरता स्यात्, तो यजादिपरतायाः सत्त्वात् अत्र भवसंज्ञा स्यात्। अल्लोपन सूत्रेण तत्र अनहकारस्य लोपः स्यात्, तस्य समाधानं कथं भवितुमर्हति इति अत्र प्रश्नः। एतस्य प्रश्नस्य समाधानम् अत्र न कृतं वर्तते। अहम् एतस्य विचारः भवति, तत्र एवं वक्तव्यं भवितुमर्हति यत् अत्र यतो हि भासंज्ञा तत्र अल्लोपोन सूत्रेण यत् कार्यं भवति तत् अंगकार्यं वर्तते। अंगकार्यस्य तस्य सत्त्वात् अत्र प्रत्ययलोपे प्रत्ययलक्षण सूत्रस्य तस्मिन् विषये प्रवृत्तिरेव न स्यात्। यतो हि यदंगम भम तस्य अनहकारस्य लोपः स्यात् इति सूत्रं तत्र वर्तते, अंगावयवान् एवं रूपेण। तो तत्र अंगकार्यं यद् वर्तते तन्लुम्ताङ्गस्य सूत्रेण तस्य निषेधः भवति इति कृत्वा अत्र भवसंज्ञा यचिव सूत्रेण न भवितुमर्हति। एवमेव तत्र पदसंज्ञापि न भवितुमर्हति स्वादिशर्वसायि सूत्रेण, किन्तु सुबन्तं सुप्तिगन्तं पद इति सूत्रेण या संज्ञा पदसंज्ञा सा संज्ञा तत्र अंग विषयिणी नास्ति इति कृत्वा तत्र यद् अंग तन्निमित्तम् अंगकार्यम् अत्र भवितुमर्हति। तो अत्र अंगकार्यं नास्ति इति कृत्वा अत्र पदसंज्ञा सा भवितुमर्हति इति समाधानम् एतस्य युक्तियुक्तं वर्तते। अग्रे तत्र पुनः विचारः भवति, दीर्घत्वयोश्च विप्रतिषेधानुपत्तिरेकयोगलक्षणत्वात् परिवीरिति इति वार्तिकं वर्तते। अर्थात् तुग् दीर्घत्वयोश्च विप्रतिषेधो नोपपद्यते। यत्र तुग् विधानं वर्तते, दीर्घत्व विधानं वर्तते, तो अनयोः यः विप्रतिषेधः स न भवितुमर्हति। कथम्? एकयोगलक्षणत्वात्, अर्थात् एकेन योगेनैव तेषां विधानं तथा भवति। अत्र कुत्र दोषः परिविः इति। अतः भाष्यकारः एतद् वार्तिकं व्याख्याति, तुग् दीर्घत्वयोः विप्रतिषेधे विप्रतिषेधो नोपपद्यते क्व परिविरिति। किं कारणं? योगलक्षणतात् एकयोगलक्षणे हि तुग् दीर्घत्वे ये लुप्ते प्रत्यये सर्वाणि प्रत्याश्रयाणि कार्याणि पर्यवसन्नानि तानि एतेन प्रत्युत्थाप्यन्ते अनेनैव तुक् अनेनैव दीर्घत्वं तदेक योगलक्षणं भवति एकलक्षणं प्रकल्पन्ते। तात्पर्यं किं वर्तते? अत्र परिपूर्वक व्येय संवरणे धातुः, तस्मात् धातोः अत्र किप् प्रत्ययः भवति। अत्र क्युप् प्रत्ययस्य अत्र सर्वापहारलोपः भवति। तो तस्मिन् समये
गृहीज्या वैवेधि इत्यादि सूत्र तत्र संप्रसारणस्य प्राप्तिर्भवति। संप्रसारणे पूर्वरूपस्य प्राप्तिर्भवति। हलः इति दीर्घस्य प्राप्तिर्भवति। ह्रस्वस्य पित् कृत तुक् इति सूत्रेण अत्र तुकः प्राप्तिर्भवति। एतेषां सर्वेषां प्राप्तिः तदैव स्यात् यदा प्रत्ययलोप प्रत्ययलक्षणेन तस्य प्रत्ययस्य तत्र स्थितिः स्यात्। स च प्रत्ययः प्रत्ययलोपे प्रत्ययलक्षणम् इति एकेनैव योगेन एतानि सर्वाणि कार्याणि उपस्थाप्यन्ते। तेन एक योग निर्दिष्टमत्व भवति। तेन अत्र परस्पर बाध्य बाधा भावक न भवतो अर्हति। तो प्रथमं तत्र किं स्यात् संप्रसारणं स्यात् दीर्घः स्यात् तुगागमो वा स्यात् इति तत्र स्थितिः विपरीता भवति। वस्तुतः अत्र वें संवरणे धातोः अत्र क्युप् प्रत्यये सति सर्वापहार लोपे प्रत्ययलोप प्रत्ययक्षणतम् आदाय पूर्वं गृहीज्यावृत्ति इति सूत्रेण तत् संप्रसारणं भवति। अनन्तरं संप्रसारणाच्च इति पूर्वरूपं भवति। तेन परि वि इति भवति। तो परि वि इत्यत्र अत्र हलः इति सूत्रेण दीर्घः प्राप्नोति। अनन्तरं च अत्र तुकः प्राप्तिर्भवति। हलः इति दीर्घस्य प्राप्तिर्भवति। तो परत्वात् तत्र दीर्घः क्रियते तेन परिवि इति सिद्ध्यति तुगागमः न भवति इति तत्र समाधानं जायते। तो एवं रूपेण अत्र स्थितिर्भवति। किन्तु एतानि सर्वाणि कार्याणि संप्रसारणादीनि तुग् दीर्घत्वादीनि च सर्वाणि तत्र प्रत्ययलोप प्रत्ययलक्षणम् इति एकेनैव योगेन उपस्थाप्यन्ते इति कृत्वा योगनिष्ठानाम् एतेषां सत्त्वात् अत्र परस्पर बाध्य बाधक भावस्य अभावात् अत्र पूर्वं तुक् भवतु दीर्घो वा भवति एतस्य निर्णयः न भवितुमर्हति इति कृत्वा तस्मिन् विषये तत्र विचारः करणीयः। भाष्यकारः समादधाति अनेन वार्तिकेन सिद्धं तु स्थानि संज्ञानुदेशात् नान्य भावस्य सिद्धमेतत् अर्थात् तत्र दोषः न भवितुमर्हति। कथं स्थानि संज्ञा अन्यभूतस्य भवतीति वक्तव्यम्। तो स्थानि संज्ञा अन्यभूतस्य भवति। अन्यभूतस्य अर्थात् आदेशस्य। तो आदेशस्य स्थानि संज्ञा भवति इति वक्तव्यम्। तो अत्र किं स्यात् अत्र तुकः प्राप्तिः स्यात् तत्र किन्तु अत्र स्थानि संज्ञा तो अत्र किं भवति यतो हि अन्यो भावः अन्यद्वस्तु स्थान्यपेक्षया आदेशः। तो अन्य भावः एव अन्य भाव्यम् इति स्वार्थे अत्र स्वयं प्रत्ययः। तो परिविवृत स्थानिनः क्युपः या संज्ञा तो तस्य व्यपदेशः किं वर्तते पित् तित् प्रत्ययः इत्यादि स लोपस्य अनेन विधीयते। ततः तन्निबन्धनं शास्त्रं प्रवर्तते। तो तन्निबन्धनं शास्त्रं तुन्निबन्धनं शास्त्रं पूर्वं प्रवर्तते। एवं हलः इति दीर्घत्व शास्त्रं प्रवर्तते। उभयो विप्रतिषेधत्वात् परत्वात् हलः इति अत्र दीर्घे सति परिवि इति सिद्ध्यति। तत्र दीर्घस्य सत्वात् पुनः तत्र तुगागमः न भवितुमर्हति इति तत्र विचारः सञ्जातः। तद्वक्तव्यं भवति इति प्रश्नः। अत्र तद्वक्तव्यं भवति अर्थात् एतस्य परिहारस्य विषये यदुक्तम् अत्र स्थानि संज्ञान्य भूतस्य भवति इति वक्तव्यं। तो तद्वक्तव्यं भवति एतत् स्वीकरणीयं वा। तदा उच्यते यद्यपि एतत् उच्यते अथवा एतर्हि स्थाने भावः नारभ्यते तत्र स्थानि संज्ञान्य भूतस्यानल विधौ इति अग्रे तस्य कथनं वर्तते तस्तेनैव वाक्येन अत्र समाधानं भवितुमर्हति। अत्र स्थानि भावस्य कथनस्य आवश्यकता नास्ति इति एवं समाधानं तत्र भाष्यकारः वदति। किन्तु अत्रापि कश्चन दोषः। कः दोषः यद्येवम् आंगो यमहनः इत्यात्मने पदं भवति इति हन्तेरेव स्यात् बधेर्न स्यात्
न काचित् हन्ते संज्ञा अस्ति या बधेरतिदिश्येत। तत्र स्थानि संज्ञा अन्यभूतस्यानल विधौ इत्युच्यते। तो या संज्ञा वर्तते तस्य अतिदेशः भवति अन्यभूतस्य। अत्र आंगो यमहनः इति सूत्रेण आंग पूर्वक यम धातु हन धातु अत्र आत्मनेपदस्य नियमनं जायते। तो यदा तत्र बधो बध तत्र हनः यदा बध आदेशः भवति तस्मिन् समये तत्र हन रूपस्य तत्र अभावात् आंगो यमहनः इति सूत्रेण आत्मनेपदस्य विधानं न भवेत्। तेन लुङ् लकारे तत्र परस्मैपदस्य एव स्वरूपं स्यात्, आत्मनेपदस्य स्वरूपं न स्यात्। यतो हि हनो बध लिङ्गि इत्यत्र अनेन सूत्रेण तत्र हनस्थाने बधादेशः भवति इति आशंका वर्तते। कथं न भवितुमर्हेत्? न हि काचित् हन्ते संज्ञा अस्ति या बधेरतिदिश्येत। हन्तेः तत्र काचन एवं भूता संज्ञा नास्ति यस्याः संज्ञायाः अतिदेशः बधे स्यात्, तेन तत्रापि आत्मनेपदस्य विधानं भवितुमर्हेत्। अतः अत्रापि कश्चन विचारः करणीयः, तस्य वारणं करणीयं येन बधेरपि आत्मनेपदस्य नियमनं भवेत्। एतत् समाधानं भाष्यकारः वदति हन्तेरपि संज्ञा अस्ति। हन्तेः संज्ञा अस्ति। का संज्ञा अस्ति? तो हन्तिरेव, अर्थात तस्य शब्दस्य या आनुपूर्वी वर्तते सा आनुपूर्वी एव तस्य संज्ञा कथ्यते। अत्र किं प्रमाणम् अथवा किम एवं भूतं विधानं येन आनुपूर्वी अपि संज्ञा रूपेण तत्र गृहीता स्यात् उच्यते स्वं रूपं शब्दस्य शब्द संज्ञा इति वचनात् स्वं रूपं शब्द संज्ञा भवति। हन्तेरपि हन्तिः संज्ञा भविष्यति। हनो बध लुङि इति सूत्रे अत्र हानित्यस्य कथनं वर्तते। तो स्वं रूपं शब्दस्य शब्द संज्ञा इति सूत्रेण हन हन इत्येव संज्ञा भविष्यति। तस्य स्वरूपम् एव संज्ञा भवति, अर्थात् आनुपूर्वी संज्ञा भवति। तेन या हन्ति रूपा संज्ञा तत्र बधादेशे सति बधेरपि तस्य अतिदेशः स्यात्। फलतः बध अपि हन पदेन गृह्यते, तेन तत्रापि आंगो यमहनः इत्यनेन आत्मनेपदस्य नियमनं जायते। फलतः न कश्चन दोषः भवति इति समाधानम् अत्र जातम्। पुनः अपि तत्र विचारः भवति भ संज्ञा ङी पश्फा गोरात्ते तु सिद्धम्। भ संज्ञा ङी पश्फा गोः आत्यो सिद्धं भवति। कथं सिद्धं भवति? भ संज्ञा यथा राज्ञः पुरुषः राजपुरुषः प्रत्ययलक्षणेतर यच्मिह इति भ संज्ञा प्राप्नोति। स्थानि संज्ञा भूतस्य अनल विधु इति वचनात् न भवति। अत्रापि तथैव भ संज्ञा प्राप्नोति प्रत्ययलक्षणमादाय, किन्तु यः आदेशः वर्तते तस्य तत्र स्थानि संज्ञा नास्ति। तो स्थानि संज्ञा तत्र नहीं, तत्र आदेशस्य लोपरूपस्य आदेशस्य स्थानि संज्ञा विषये तत्र प्रतिवृत्तिः कथम् अनल विधौ वर्तते। अत्र अल विधिरस्ति। यतो हि अत्र अल विधित्वं कथं वर्तते एतस्यापि ज्ञानं करणीयम्। यतो हि अत्र यच् इति लिखितं वर्तते। यकारे स्वादौ अजादौ प्रत्यपरे, तो यकारो अपि अल भवति अच अपि अल भवति इति कृत्वा अनल विधौ इत्यस्य निषेधः भवति। एवमेव ङी चित्रायां जाता चित्रा प्रत्यय लक्षणेन अनन्तत्वात् इकारः प्राप्नोति। स्थानि स्थानि संज्ञान्य भूतस्यानल विधु इति वचनात् न भवति। किं स्वरूपम् अत्र वर्तते? तो चित्रायां जाता इति विग्रहे अत्र तत्र जाता इत्यनेन अण प्रत्ययः भवति।
अनन्तरं तत्र चित्रा रेवती रोहिणीभ्यः स्त्रियाम् उपसंख्यानम् इस सूत्रेण अणः लुक जायते। तो तस्य विहितस्य अणः प्रत्ययलोपे प्रत्ययलक्षणेन तत्र आनयनं विधाय अत्र टिड्ढण इति सूत्रेण ङीपि सति चित्री इति करणीयम्। चित्रा इति कथं भवति इति प्रश्नः। अस्यापि समाधानं भवति स्थानसंज्ञान्य भूतस्यानल् विधौ इति वचनात् न भवति। अत्र यः ङीप् वर्तते तस्यापि अत्र अलविधित्वं वर्तते। कथं? टिड्ढाण इत्यत्र यः वर्तते अणन् तत्त्वात् भवति। अत्र अण अकार रूपः सोऽपि अण भवति, तत्र अल भवति। अतएव तस्य अलविधित्वम्। अतएव तत्र प्रतिपादितवान् तत्र प्रदीपकारः टिड्ढाण इत्यत्र अत इत्यधिकारात् ङीपः अलविधित्वम् अकारान्तात् भवति। तो अतिथि कथनात् अत्र अलविधित्वम् एतस्य भवति। एवं रूपेण अलविधित्वम् एतत् साधितत्वात् एतस्य तत्र प्रवृत्तिरेव न जायते। प्रवृत्त्यभावात् तत्र न कश्चन दोषः इति प्रतिपाद्यते। श्फ विषये वतण्डी इति शब्दः स्त्री प्रत्ययान्तः वर्तते। अत्र वतण्डी शब्दात् अत्र यो हि वतण्ड शब्दः वर्तते तस्य तत्र गोत्रापत्ये अत्र श्फ नहीं स्फ प्रत्यय गोत्रापत्ये अत्र य प्रत्यय गर्गादिभ्यो य इति सूत्रेण अर्थे य प्रत्यय भवति। तेन वातण्ड्यो इति शब्दः भवति। तस्मात् तत्र इत्वात् अत्र ङीपि सति वतण्डी इति जायते। अत्र प्रत्ययलक्षणेन य प्रत्ययम् आदाय प्राचां श्फ तद्धितः इति सूत्रेण अत्र अश्फ प्रत्ययस्य प्राप्तिः भवति। तेन वतण्डायनः इति रूपं वतण्डायनः इति रूपं स्यात् अथवा तत्र स्त्रीत्व वतण्डायिनी इति स्यात् यथा तत्र गार्ग्याणी भवति इति रूपेण। कथम् एवं रूपेण एतस्य स्वरूपं जायते? अत्रापि उच्यते स्थानि संज्ञान्य भूतस्यानल् विधौ इति वचनात् न भवति। अत्रापि अतः इत्यस्य अधिकारः वर्तते। तो अतः इत्यस्य अधिकारस्य तत्सत्त्वात् अत्रापि अलविधित्वं फलतः अत्रापि श्फ प्रत्ययः न भवति। एवं रूपेण अत्र समाधानं जायते। एवं गोरात्वम् एतानि सर्वाणि प्रयोजनानि स्थान संज्ञान्य भूतस्यानल् विधौ इति वाक्यस्य तत्र कथितानि भवन्ति। गोरात्वम् यथा गाम् इच्छति इति गव्यति। तो गाम् इच्छति इति विग्रहे अत्र क्यच् प्रत्ययः तेन गोयति गोय इति भवति। यकारादौ प्रत्ययपरे अत्र गो इति ओकारस्य अत्र वान्तो इ प्रत्यय इति सूत्रेण अत्र अवादेशे गव्य इति भवति। स्वादिकार्ये तत्र धातु संज्ञायां जातायां लट् तिपि सति गव्यति इति रूपं जायते। तो अत्र यतो हि अत्रापि पदसंज्ञा जायते। पदसंज्ञात्वात् अत्र गो घटकस्य गो इति शब्दात् विहितः यः अम् प्रत्ययः तस्य लुक् भवति। तेन अत्र प्रत्ययलक्षणेन तम अम प्रत्ययम् आदाय औतोंशसे इति आत्मं कृत्वा गायति इति रूपं करणीयं न तु गव्यति इति रूपं करणीयम् इति प्रश्नः भवति। एतस्य अपि समाधानं जायते स्थान संज्ञान्य भूतस्यानल् विधौ इति वचनात् न भवति। तो अत्र किमस्ति? यतो हि औतोंशसो इत्यत्र अचि इत्यस्य अनुवर्तनं जायते। तो अचि इत्यस्य अनुवर्तनस्य सत्त्वात् अत्रापि अलविधित्वं वर्तते। फलतः स्थानीय संज्ञान्य भूतस्यानल् विधौ इति वचनस्य अत्र सत्त्वात् प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य प्रवृत्ति अनलविधित्व विषये न भवति इत्यर्थः। एवं रूपेण एतस्य समाधानं जायते। अग्रेपि तत्र दोषः भवति। तस्य दोषो गौ नकार लोपे त्वें विधयः। तत्र
दोषः अपि वर्तते कश्चन। तस्य एतस्य लक्षणस्य दोषः ङौ नकारलोपः। यथा आर्द्रे चर्मन् लोहिते चर्मन्, तो आर्द्रे चर्मणि लोहिते चर्मणि इति स्वरूपम् अत्र वर्तते। अत्र सुपां सुलुक इति सूत्रेण ङि प्रत्ययस्य लोपः भवति, तेन आर्द्रे चर्मन् लोहिते चर्मन् इति भवति। अत्र प्रत्ययलोप प्रत्ययलक्षणम् इति सूत्रेण अत्र ङि प्रत्ययम् आदाय यचिभम् इति सूत्रेण भव संज्ञा भवति। तो भव संज्ञायाः सत्वात् अत्र नकारस्य लोपः न स्यात्। अथ च तत्र अल्लोपो न इति सूत्रस्य प्रवृत्ति स्यात्, या विवाहसंज्ञेष्यो इति सूत्रस्य प्रवृत्ति स्यात्। तत् उच्यते स्थानि संज्ञान्यभूतस्यान्यभ्यो इति विचात् न भवति। तो अत्र भवसंज्ञायाः अभावात् अत्र तत्र न लोपः न भवति, न लोपः प्राप्नोति। तस्य नङीषु बुद्ध्यो इति सूत्रेण निषेधः भवति। तेन अत्र लोहिते चर्मन् आर्द्रे चर्मन् इति रूपं जायते। एवं इत्व विषये चिन्तनं वर्तते। आशीः इति रूपं वर्तते। अत्र आङ् पूर्वक शास धातुः वर्तते। अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण अत्रापि तत्र तिप् प्रत्ययम् आदाय हलि इति हलिच इति सूत्रेण इत्वं भवति। तस्य तत्र हलिच इति सूत्र भवति। व्रोरुब्धा इति सूत्रेण अत्र दीर्घः भवति, आशीः इति रूपं जायते। अत्र हलिच इति सूत्रेण तत्र शास् इदं हलो इति सूत्रेण अत्र इत्वं भवति। व्रोरुब्धा इति दीर्घः भवति, तेन आशी इति रूपं जायते। तो अत्र प्रत्ययलोपे प्रत्ययलक्षणेन तत्र प्रत्ययम् आदाय अत्र शास् इदं हलो इति इत्वं यद्भावति। किन्तु अत्रापि हलि इत्यस्य कथनात् अत्रापि यतोहि अनल् नारणे तत्र अल् विधिः भवति, फलतः अत्रापि इत्वं न स्यात् इति अयं दोषः। एवमेव इम् अत्रिणेट् इति रूपम्। अत्रिणः इम् इति सूत्रेण अत्र यतोहि अत्र त्रिः धातुः भवति। तत्र अदादि तत्र तो तत्र रुधादि प्रकरणस्य तो अत्रिहत्ति इति भवति। अत्र अश्नम् जायते। अश्नम् इत्यत्र तत्र न इति अवशिष्यते, तेन अत्रि न ह इति भवति। अत्रि न ति इति जायते। ति इत्यस्यकारस्य लोपे कृते सति अत्र हलङ्याभ्यो दीर्घासूत्रप्रयुक्तं हलित सूत्रे तस्य लोपः जायते। अत्रिणः इम् इति सूत्रेण अत्र इम् आगमः भवति। स च इम् आगमः तत्र नकारस्य अकारात् पश्चात् भवति। तेन अत्रिण इम् ह इति जायते। तत्र गुणे सति अत्रिनेह इति भवति। नकारसरणत्वे अत्रिणेह इति भवति। होढः इति ढकारः। झलां झलं जस्वन्त इति जस्त्वम्। अथ च खरिच इति चर्ते कृते सति अत्रिणेट् इति रूपं भवति। यतोहि अत्रापि त्रिणः इम् इत्यत्र हलि इत्यस्य तत्र अनुवर्तनं जायते इति कृत्वा अत्रापि अलविधित्वात् स्थानीभूता संज्ञानविधौ इति वचनात् अत्रापि तत्र इम प्रत्यय इम आगमः न स्यात्। फलतः एते दोषाः सन्ति। अपि च एकः अपरोपि दोषः वर्तते। सूत्रं च भिद्यते। सूत्रस्यापि स्वरूपं तत्र भिन्नं स्यात्। अयमपि अपरः दोषः। फलतः स्थानसंज्ञानभूतस्य अनलविधौ एवं रूपं यत् स्वरूपं दत्तं वर्तते तत्र स्वीकरणीयं वा न वा स्वीकरणीयं, किम् तस्मिन् विषये करणीयम् इति विषये भाष्यकारः समददाति।
यथा न्यासमेव अस्तु, यथा स्वरूपं वर्तते सूत्रस्य तथैव स्वीकरणीयम्। तदा पुनः क्षेपः भवति, एतस्य न्यासस्य अभावे सतो निमित्ताभावात् तत्संज्ञाभावः तुग्दीर्घत्वयोश्च प्रतिषेधानुपपत्तिरेकयोगलक्षणत्वात् परिवीः इति एते अनेके दोषाः ये दत्ताः सन्ति तेषां समेषां समाधानं कथं स्यात् इति प्रश्नः। भाष्यकारः कथयति, नैष दोषः वक्षत्यत्र परिहारम्। अत्र एतस्य परिहारम् अपि वक्ष्यति, अग्रे तत्र समाधानं तस्याति। तत्र पूर्वं परिवीः इति विषये समाधानं दीयते। यः परिवीः इति शास्त्र परविप्रतिषेधेन परत्वात् दीर्घत्वम्। अत्र परविप्रतिषेधेनैव एतस्य समाधानं स्यात्, तस्य आवश्यकता एव नास्ति इति एवं रूपेण तत्र समाधानं परिवीः इत्यत्र दीयते। अपि च यानि तानि अन्यानि तत्र दोषाः दोष तत्र अन्यानि तत्र उदाहरणानि यत्र दोषः वर्तते दीर्घस्य विषये तत्रापि विप्रतिषेधानुपत्ति तस्यापि समाधानं भवति, यतो हि पृथक् निर्देशकरणात् तत्र न कश्चन दोषः। एवं रूपम् अत्र व्याख्यानं जातम्। अधुना कानि पुनः अस्य योगस्य प्रयोजनानि इति विषये चिन्तनं वर्तते। अत्र एकः विचारः भवति। इतः पूर्वं भाष्यकारः एतस्य सूत्रस्य प्रयोजनविषये तत्र पूर्वं विचारितवान् यत् एवमस्ति, विचारितवान् यत् किमर्थं पुनरिदमुच्यते। तो किमर्थं पुनः इदं सूत्रम् उच्यते, अर्थात एतत् सूत्रस्य कानि प्रयोजनानि सन्ति येषां सिद्धये एतत् सूत्रम् आवश्यकं भवति इति विचारः सञ्जातः। पुनः कानि पुनः अस्य योगस्य प्रयोजनानि इति पुनः एवं भूता तत्र जिज्ञासा कृता वर्तते। तेन तु इत्थं प्रतीयते, भाष्यकारः एतत् सूत्रस्य व्याख्यानावसरे प्रयोजनं कथयित्वापि विस्मृतवान्, अतः एव पुनः एतस्य सूत्रस्य प्रयोजनविषये तत्र विचारं विदधाति इत्थं प्रतीयते। किन्तु एवं नास्ति, यतो हि पूर्वम् एतत् सूत्रकरणे का युक्तिः वर्तते इति विषये प्रश्नः सञ्जातः। अर्थात एतत् सूत्रकरणे तत्र के हेतवः सन्ति, काश्च युक्तयः सन्ति यदर्थम् एतत् सूत्रं करणीयम्। अधुना तु एतस्य सूत्रस्य कानि भूतानि प्रयोजनानि येषां प्रयोजनानां सिद्धये एतत् सूत्रम् अतीव आवश्यकं भवति इति रीत्या अत्र प्रसंगः एव भिन्नः उभयत्र वर्तते, अतः पुनरुक्ति प्रसंगः नास्ति इति वक्तव्यं भवति। तर्हि प्रयोजन विषये तत्र चिन्तनं क्रियते। प्रयोजनम् अपृक्तशिलोपे नुमामौ गुणवृद्धि दीर्घत्वे माडांश्नं विधयः। अपृक्तलोपे शिलोपे च कृते नुम अमामौ गुण वृद्धि दीर्घत्वम् इम अडाटौ श्नम विधि एतानि प्रयोजनानि एतस्य सूत्रस्य सन्ति। तेषां क्रमशः विचारः क्रियते। पूर्वं वर्तते तत्र विचारसमये पूर्वं नुम विषये विचारः भवति। अग्ने त्रीते बाजिना त्रिषडस्था ताता पिण्डानाम्। अत्र शेष छन्दसि इति सूत्रेण अत्र शे इत्यस्य लोपः भवति, त्रीणि इत्यत्र तानि तानि
तानि तानि इत्यत्र तेन त्रीन् तान् इति भवति तत्र प्रत्यलोप प्रत्यलक्षणम् इति सूत्रेण तत्र पदसंज्ञायां जातायां नकारस्य लोपः भवति तेन अग्ने त्रीते बाजिना त्रिषठस्था ताता पिण्डनम् इति भवति। अत्र एतत् सूत्रं न भवेत् चेत् तर्हि पदसंज्ञायाः अभावात् नकारस्य श्रवणं स्यात् तेन अग्ने त्रीते बाजिना त्रिषठस्था तेन अग्ने त्रीणते बाजिना त्रीणषठस्था तान् तान् पिण्डानाम् एवं रूपेण स्थितिः स्यात्। एतस्य सूत्रस्य सत्त्वात् अत्र प्रत्ययलोपे प्रत्ययलक्षणेन अत्र तत्प्रत्ययम् आदाय पदसंज्ञायां जातायां नकारस्य लोपे तत्र एवं भूतं स्वरूपम् अत्र भवति प्रयोगस्य। अमावौ इति विषये हे अनड्वन् हे अनड्वन् अत्र अनडुः शब्दः तत्र एकः संबोधन विषयः वर्तते हे अनड्वन् इत्यत्र अपरश्च अनड्वान् इति प्रथमविभक्तेः एकवचनस्य रूपं वर्तते। अत्र अनड्वन् इत्यत्र संबोधने अम् सम्बुद्धो इति अम् भवति अमागमः भवति तत्र सुपरे संबुद्धिपरे अनड्वान् इत्यत्र तत्र आम् भवति संबुद्ध तत्र सर्वनामस्थाने परे। तो अत्र संबुद्धेः यद्यपि लोपः सञ्जातः एवमेव अनड्वान् इत्यत्रापि हल्ग्याभ्यो दीर्घास्तु सूत्रेण तत्र सु इत्यस्य लोपः सञ्जातः। तत्र सु इत्यस्य अभावात् अत्र संबुद्धि इत्यस्य अभावात् अत्र अम् संबुद्धि इति अमागमस्य स्वानुडुहोरामुदात्तः इति सूत्रेण आम् आगमस्य विधानं कथं भवितुमर्हति। यदा एतत् सूत्रं वर्तते प्रत्यलोप प्रत्ययलक्षणेन तं प्रत्ययम् आदाय अत्र अम् प्रत्ययः हे अनड्वन् इत्यत्र अमागमः हे अनड्वन् इत्यत्र अम् सम्बुद्धो इति सूत्रेण तत्र अनडुः शब्दात् तत्र आमागमः भवति तेन अयोः सिद्धिर्भवति। एवं गुणः अधोक अलेट दुह प्रपूरणे लिह आस्वादने धातुः अत्र लङ्लकारः अडागमः अदुह अलिट् इति भवति तिप् प्रत्ययः अदुह ति अलिह ति इति भवति ति घटकस्य इकारस्य लोपे सति तस्य तकारस्य हल्ग्याभिदीर्घास्तुतस्य प्रयुक्तं हरिति लोपः भवति। अत्र तं प्रत्ययम् आदाय अत्र यतोहि अत्र दुह धातुः लिह धातुः उभौ अपि धातौ तत्र अदादिगणे पठितौ वर्तेते फलतः यदा तिप् प्रत्ययः तदा तस्य सार्वधातुक संज्ञा भवति कर्तरिशब्देन शप् प्रत्ययः भवति तस्य च अधिप्रत्ययः शप् इति लुक् भवति तकारस्य च लुक् भवति फलतः अत्र गुणः यः भवति तस्य गुणः कथं स्यात् यतोहि अत्र ति प्रत्ययम् आदाय पुगन्त लघुधस्य सूत्रेण गुणे कृति अदेह अधोह अलेह इति भवति किन्तु अत्र प्रत्ययलोपे प्रत्ययलक्षणे सत्त्वात् तेन प्रत्ययम् आदाय अत्र गुणे कृते सति अदुह अदोह इति भवति। अत्र होढ इति ढकारस्य प्राप्तिः किन्तु अत्र अयं दादि धातुः फलतः दादे धातुर्घ इति घ भवति एकाचो भष्व तेन भष्भावः भवति अधोघ जस्त्वे चर्त्वे च कृते अधोक् इति भवति। अलेह इत्यत्र अत्र हकारस्य स्थाने होढ इति ढ भवति जस्त्वे चर्त्वे च कृते सति अलेट् इति भवति। एवम् अत्र स्वरूपः एवं न्यमाट् इति मृज वृद्धौ इति धातुः वर्तते मृज अत्र मृज धातोः निपूर्वक अत्र मृज धातुः अत्रापि लङ्लकारः अडागमः नि मृज ति इति भवति। अत्रापि तत्र
शप प्रत्यय तस्य लुकृसति तो न्यमृज ति इति भवति नृमृज इत्येव भवति यतो ति इत्यस्य लोपः इकारस्य लोपः तन्न तकारस्य हलङ् लोपः अत्रापि मृजेर वृद्धि वृद्धि कथं स्यात् तो प्रत्यलोप प्रत्यलक्षणेन तत्र ति प्रत्ययम् आदाय अत्रापि वृद्धौ सत्यां न्यमार्ज इति भवति जकारस्य तत्र ब्रश्य भ्रज इत्यनेन षत्वे जस्त्वे चर्त्वे च कृते सति न्यमार्ट इति रूपं जायते दीर्घत्वम् अग्ने त्रीते बाजिना त्रि षडस्था ताता पिण्डानाम् अत्र दीर्घ विषय चिन्तनम् यतो हि अत्र त्रि शब्दः नपुंसकलिङ्गः एवं तत्र शब्दः नपुंसकलिङ्गः बहुवचने अत्र तत्र जस् प्रत्ययः भवति जसषो इति षि तत्र आदेशः भवति अनन्तरं तत्र सर्वत्र नपुंसकस्य झर्षः इति नुमागमः त्रि न इ त न इ इति भवति अत्र शेष छन्दे षि इत्यस्य लोपे सति त्रीन् एव इति रूपं निष्पद्यते तन इति रूपं निष्पद्यते किन्तु प्रत्ययलोप प्रत्ययलक्षणेन तत्र षि आदाय यतो हि षि सर्वनामस्तेन सर्वनामस्य संज्ञा भवति फलतः सर्वनामस्य सम्पूति सूत्रेण दीर्घः जायते तेन त्रीन् तान् तान् इति जायते नकारस्य लोपे त्रि इति ता इति च निष्पद्यते रूप तो अत्रापि चेत् प्रत्ययलोप प्रत्ययसूत्रं न स्यात् एतेषां प्रयोजनानां सिद्धि न भवितुमर्हति एवं इम् अत्रिणेट् यस्य प्रसाधनं पूर्वम् अस्माभिः उक्तम् अत्रापि इम् प्रत्ययः हलादौ तत्र प्रत्ययपरे भवति तस्य अत्रापि प्रत्ययलोप प्रत्ययलक्षणम् आदाय तत्र कार्यं साध्यते अन्यथा अत्रिणे इति सूत्रेण अत्र इमागमः न भवितुमर्हति एवम् अडाटौ अडाटौ कुत्र भवति अडागमः अत्र लुङ् लङ् लङ् षुडुदात्तः इति सूत्रेण अडागमः भवति किन्तु यदा तत्र अडागमः यतो हि दुः धातुः लिह् धातुः वर्तते एयः इत्यत्र री धातुः वर्तते औनः इत्यत्र उन्दी धातुः वर्तते अधोक अलेट् इत्यस्य साधुत्व प्रकारम् अस्माभिः पूर्वम् उक्तम् एयः औनः विषये उच्यते तत्र री धातुः तस्मात् लङ् लकारः तिप् प्रत्ययः शप भवति अत्र इ धातु यदा लिङ् लकारः भवति लङ् लकारः भवति तिप् प्रत्ययः भवति तिप् सर्वधातु संज्ञां शप् प्रत्ययः भवति शपः श्लू जायते श्लौ इति द्वित्वं भवति तत्र री री औरि इति जायते औरित्यवस्थायाम् आरि त इत्यवस्थायां तक इत्यस्य तत्र अर्थ प्रत्ययो इति निश्चितेन इत्वं भवति तर्हि इ रि त इति भवति रि इत्यस्य गुणे सति रि अर् इति जायते अनन्तरम् अभ्यासस्य सवर्णे इस सूत्रेण इयं सति तत्र इयर्त इति भवति तकारस्य ततः हलङ्याय लोपः जायते अत्र अडागमः न स्यात् यतो हि तत्र लोपः सञ्जातः तस्य फलतः अत्र एयः इति रूपं न सिद्ध्येत् यदा प्रत्ययलोप प्रत्ययलक्षणे तत्र लङ्घस्थानिकः तकारः आनीयते तदा अत्र आडादीनः सूत्रेण आडागमः आटस्य वृत्तौ सत्याम् अय्यर् इति भवति रेफस्य विसर्गे सति अय्यः इति भवति एवमेव उन्दी धातुः वर्तते उन्दी धातुः अत्रापि लङ् लकारः सिप् प्रत्ययः श्नं भवति श्नान्न लोपः इति उन्दी घटकस्य नकारस्य लोपः जायते तत्र उनद् इति रूपं जायते उनद् इत्यवस्थायाम् अत्र यः तकारः तस्य हलङ्याय लोपे सति उनद् इति वर्तते अत्रापि लङ्घः अभावात् अत्रापि आडादिनोत्तरे आडागमः न स्यात् किन्तु यदा प्रत्ययलोप प्रत्ययलक्षणम् आनीयते अत्रापि आडागमः भवति आडागमे सति आटस्य वृद्धौ स्यात्ताम् औनद् इति रूपं जायते दकारस्य तस्य इति रू कृते
रेफस्य विसर्गे कृते औनः इति रूपं भवति। तो एवं एतेषु स्थलेषु एतस्य सर्वस्य कार्यस्य सिद्धये प्रत्ययलोपे प्रत्ययलक्षणे सूत्रम् आवश्यकं भवति। एवं तत्र विचारः सञ्जातः। भाष्यकारः कथयति महता प्रयत्नेन एतानि प्रयोजनानि भवता दर्शितानि एतस् सूत्रस्य, किन्तु एतानि प्रयोजनानि न कान्यपि भवितुमर्हन्ति। कथम्? एतेषु सर्वेषु स्थलेषु यः अभावः वर्तते तस्य स्थानिवदादेशो नलविधौ इति सूत्रेण तत्प्रत्ययस्य अतिदेशे सति तस्मिन् परे स्वयमेव एतानि कार्याणि स्युः। किमर्थम्? अनेन सूत्रेण। भाष्यकारः प्रतिपादयति नैतानि सन्ति प्रयोजनानि, एतानि प्रयोजनानि न सन्ति। कथम्? स्थानीय भावेनापि एतानि सिद्धानि। तत्र स्थानिदादेशो विधौ इति सूत्रेण एतेषां साधुत्वं भवितुमर्हति। अत्र एतस्य तात्पर्यम् इत्थं वर्तते, यत्र यत्र यः धर्मः आनीयते चेत् स धर्मः अलमात्रवृत्तिधर्मः तत्र तु अचः परस्मिन् पूर्वविधौ इति सूत्रेण समाधानं भवितुमर्हति। यत्र च सः धर्मः तत्र अलमात्रवृत्तिधर्मः नास्ति, फलतः तत्र सार्वधादेशो नलविधौ इति सूत्रेण समाधानं भविष्यति। भाष्यकारः तत्र एतस्मिन् विषये पुनः शङ्कते न सिद्ध्यन्ति, अर्थात् एतानि प्रयोजनानि स्थानिभावेन न तत्र सिद्धानि भवितुमर्हन्ति। कथम्? आदेशः स्थानिवत् इत्युच्यते, न च लोपः आदेशः। अर्थात् आदेशः यः भवति सः भावरूपः भवति। यथा अत्र गेर्यः इति सूत्रेण ङेयस्थाने तत्र य इति भवति। तो अत्र य इति भावरूपः आदेशः स दृश्यते, अतः तत्र स्थानिभावः जायते। तेन सुप्तधर्मसत्त्वात् सुविच इत्यनेन दीर्घे सति रामा इति रूपं सिद्ध्यति। किन्तु अत्र लोपरूपः आदेशः यः वर्तते सः आदेशः एव नास्ति, यतोहि न भावरूपः अभावरूपः सः वर्तते। भाष्यकारः कथयति एवं नास्ति, लोपोऽपि आदेशः, अर्थात् लोपः अपि आदेशः भवति। कथं लोपः आदेशः भवति? प्रश्नः भवति। यतोहि आदेश इति शब्दस्य का व्युत्पत्तिः? आदिश्यते यः सः आदेशः। अत्र आङ् पूर्वक दिश अतिसर्जने धातोः अत्र कर्मणि घञ् प्रत्ययः वर्तते, तेन आदेशः इति रूपं सिद्ध्यति। आदिश्यते यः सः आदेशः, यस्य कस्यापि आदेशः भवतु। तो लोपश्चापि अतिदिश्यते आदिश्यते, तस्यापि तत्र स्वरूपं भवत्येव। सः अभावरूपः आदेशः वर्तते, न तु भावरूपः आदेशः, किन्तु आदेशस्तु वर्तते एव। तर्हि तत्रापि स्थानिद्भावे सति पूर्वं कथितानि यानि प्रयोजनानि तानि सर्वाणि सिद्ध्यन्ति। एतत्सूत्रम् अनावश्यकमेव इति साध्यते। अत्र उच्यते दोषः खल्वपि स्यात् यदि लोपः न आदेशः स्यात्। अर्थात् एतानि प्रयोजनानि तु न सिद्ध्यन्ति, तत्तु अन्यदेव वर्तते। चेत् लोपः आदेशः न स्वीक्रियते अन्यत्रापि दोषः स्युः। कथम्? इह अचः परस्मिन् पूर्वविधौ इत्यस्य योगस्य भूयिष्ठानि लोप उदाहरणानि तानि न स्युः। अचः परस्मिन् पूर्वविधौ इति सूत्रस्य तत्र एवं भूतानि अनेकानि उदाहरणानि, भूयिष्ठानि अर्थात् बहूनि एवं भूतानि उदाहरणानि सन्ति, तत्र यानि लोप रूप उदाहरणानि सन्ति तेषां सिद्धिः न भवितुमर्हति। अतः आदेशः लोप रूपोऽपि आदेशः गृहीतव्यः। तत्र स्थानिभाव विधानेन एतानि कार्याणि स्वतः भविष्यन्ति। एतत्सूत्रम् आवश्यकं न इति ज्ञाप्यते। अत्रोच्यते यत्र तर्हि स्थानिभावः नास्ति तदर्थम् अम्योगः वक्तव्यः। भवतु मन्यते यत्र लोप रूपः आदेशः तत्रापि स्थानिभावेन कार्यं भवितुमर्हति, किन्तु
एवं भूतम किमपि स्थलं वर्तते यत्र स्थानित भावः न भवितुमर्हति कार्यं च करणीयं भवति। तो एवं भूतम यत् प्रयोजनं तत् एतस्य सूत्रस्य स्यात् तदर्थम् एतत् सूत्रम् आवश्यकं वर्तते। प्रश्नः भवति क्व च स्थानित भावः नास्ति। उच्यते यः अलविधि। किं प्रयोजनं? प्रयोजनं गौ नकार लोपे त्वेम विधयः। तत्र प्रयोजनं वर्तते तत्र गौ नकार लोपे त्वेम विषयः। तो गौ नकार लोप अर्थात अत्र हे चर्मन इत्यादि विषय तत्र यः विचारः पूर्वमागतः सः अत्र एतस्य स्यात्। तत्र गौ ङि विषये नकार लोप विषये नकार लोप विषये तत्र आगतं पूर्वमेव। तत्र एवमेव तत्र तत्र नकार लोप विषये यत् प्रयोजनं पूर्वम् आगतं तद्विषये अथ च तत्र ईत्व विषये और एम विषये एतानि प्रयोजनानि एम विषयतः त्रिणेट् अत्रिणेट् इति एम विषयः एम ईत्व विषय आशीः इति ईत्व विषयः तस्मिन् विषये एतत् प्रयोजनं वर्तते। भ संज्ञा ङि पष्फा गोरात्युश्च दोषो भवति। तत्र उच्यते एतत् स्वीकारेऽपि भ संज्ञा विषये ङि वी प्रत्यय ष्फा विषये गोरात् विषये दोषः भवति। तदा उच्यते भ संज्ञायां तावन्न दोषः अर्थात भ संज्ञायां जातायां ते दोषाः तत्र वारणीयाः भवन्ति। यतोहि आचार्य प्रवृत्तिर्ज्ञापयति न प्रत्यय लक्षणेन भ संज्ञा भवति। अर्थात भ संज्ञा प्रत्यय लक्षणम् आदाय न भवतु बर्हति। एतत् किं प्रमाणम्? तद् भवति प्रमाणं न ङि संविध्यो गौ तु प्रतिषेधं शास्ति। अत्र ङि परे यत् नकार लोपस्य प्रतिषेधः सूत्रकारः शास्ति तेन ज्ञायते यत् प्रत्यय लोपे प्रत्यय लक्षणेन प्रत्ययम् आदाय भ संज्ञा न करणीयम्। अन्यथा अत्र ङि परे भ संज्ञा सत्वात् पद संज्ञा अभावात् स्वयमेव नकार लोपः न स्यात्। किमर्थं पुनः अत्र ङि ग्रहण संविद्धि सूत्रेण अत्र ङि ग्रहणं कृतं वर्तते। तद् ङि ग्रहणं व्यर्थीभूय कल्पयति भ संज्ञा विषये प्रत्ययलोप प्रत्ययलक्षण सूत्रं न प्रवर्तते। तेन अत्र दोषः न भवति। अत्र भ संज्ञा विषये तत्र दोषः नास्ति। गीप्यपि तत्र नैवं विज्ञायते अण्णन्तात् अकारान्तात् इति। तत्र ङीप् विषये उच्यते नैवं विज्ञायते अण्णन्तात् अकारान्तात्। अण्णन्तात् अकारान्तात् अत्र ङीप् प्रत्ययः भवति इति न भूयते। किं तर्हि अण्यो अकारः। तो अणः यः अकारः वर्तते तस्य अत्र उच्यते। तेन अत्र एतस्य सूत्रस्य आवश्यकता भवति। एवं गोरात्वेपि गोः आत्मविषये नैवं विज्ञायते अमि अचि इति। किं विज्ञायते तर्हि कथं तर्हि अच्छमि अजादौ अमि परे। एवं एतेषां समाधानम् अत्र तथा विहितं वर्तते। यद्यपि उच्यते प्रयोजनान्यपि तर्हि नैतानि सन्ति। अर्थात एतानि प्रयोजनानि न भवितुमर्हन्ति। यत्तावत् उच्यते ङौ नकार लोपः क्रियते तन्न्यासेव न ङि संविध्योः इति। अनेनैव तस्य समाधानं स्यात्। इत्त्वमपि वक्ष्यते शास इत्त्वे आशासः क्वौ इति अग्रे भविष्यति। अर्थात शासः तत्र इत्ते कृतेपि अस्मिन् सूत्रे नियमार्थम् एतद् भविष्यति। आशास इत्यादौ मा भूत् अकृते तु विध्यर्थम्। एतेन तु शास अनुशिष्टौ इत्यस्यैव तत्र ग्रहणं करणीयम्। इम विधिरपि
हल इति निवृत्तम अर्थात तत्र हल इति ग्रहणं न क्रियते। तो हल इत्यस्य भावात् अत्रापि प्रत्ययलोप प्रत्ययलक्षणम् इति सूत्रेण अत्र प्रवृत्ति भवितुमर्हति। यदि हल इति निवृत्तं तृणहानि अत्रापि प्राप्नोति इति प्रश्नः भवति, तर्हि उच्यते एवं तर्हि अचिन इत्यनुवर्तिष्यते। अचि प्रत्यय न भवति एवं रूपेण तत्र अनुवर्तनं क्रियते। न तर्हि इदानीम् अयं योगः वक्तव्यः। फलतः अयं योगः प्रत्ययलोपे प्रत्ययलक्षणम् इति रूपं योगः न वक्तव्यः, एतस्य आवश्यकता न भवति। यतो हि यानि प्रयोजनानि भवतः अत्र उदाहृतानि तानि सर्वाणि निराकृतानि भवन्ति। अतः इदानीम् अयं योगः न वक्तव्यः एवं रूपेण तस्य प्रत्याख्यानस्य स्वरूपं सम्यक्तया स्थाप्यते भाष्यकारेण। किन्तु पुनः कथयति भाष्यकारः वक्तव्यश्च, एतस्य प्रयोजनं वक्तव्यम्। किं प्रयोजनं? प्रत्ययं गृहीत्वा यत् उच्यते तत् प्रत्ययलक्षणेन यथा स्यात्। अर्थात प्रत्ययं गृहीत्वा यत् कार्यं भवति तत् प्रत्ययलक्षणेन यथा स्यात्, शब्दं गृहीत्वा यद् उच्यते तत् प्रत्ययलक्षणेन मा भूत्। अर्थात प्रत्ययम् उद्दिश्य प्रत्ययं निमित्तीकृत्य यत् किमपि कार्यं तत् प्रत्ययलोप प्रत्ययलक्षणं तस्य प्रवृत्ति भवति। किन्तु शब्दं गृहीत्वा यत् कार्यम् उच्यते तत् प्रत्ययलक्षणे न भवेत् इति इत्यर्थम् एतत् सूत्रं वर्तते। किं प्रयोजनम् एतस्य वर्तते? यथा शोभनादृशदः अस्य सुदृशद ब्राह्मणः, अत्र सोर् मनसि अलोमसि इत्यनेन स्वरः न भवेत्, एतदर्थम् अत्र प्रत्ययलोपे प्रत्ययलक्षण सूत्रम् आवश्यकं वर्तते। इत्थं भगवता भाष्यकारेण सम्यक्तया सर्वाः तत्र सर्वे ये तत्र व्याख्यान विषयाः सन्ति समेषां सम्यक्तया व्याख्यानं विधाय एतस्य सूत्रस्य तत्र विचारः अतीव शोभनः भगवता भाष्यकारेण कृतः वर्तते। यतो हि समयोपि सम्पूर्णः सञ्जातः, एतत् सूत्र व्याख्यानमपि सम्पूर्णं सञ्जातः इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।